तदन्वने च नमो गिरिशयाय च शिविचाय च नमो मीढुष्टमाय च कुमते च नमो पशुवाय च वामनाय च नमो बृहते च वर्गीयसे च नमो वृद्धाय च सवृते च नमो ग्र्याय च प्रथमाय च नमः आसवे च जिराय च नमः शीघ्राय च सेव्याय च नमो ऊर्म्याय च औस्वन्याय च नमो नाधेय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च पगलभाय च नमो जघन्याय च विज्ञाय च नमः सोभ्याय च प्रतिसजाय च नमो जाम्याय च क्षेम्याय च नमः श्लोक्याय च वसान्याय च नमः उपर्जाय च खल्याय च नमो वन्याय च गत्याय च नमः श्रवाय च प्रतिसवाय च नमः आसुखेडाय च सुरदाय च नमः सूराय च वभेदिने च नमो बिल्मिने च कवचिने च नमो बर्मिडे च परूतिने च नमः सुदाय च सुदसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो स्नवे च प्रवृषाय च नमो निकंगिडे च कुदिमते च नमस्तीक्ष्णे कवे च युधिने च नमः स्वायुधाय च सुधन्वने च नमः स्तुत्याय च वध्याय च नमः काट्याय च नीप्याय च नमः कुल्याय च सर्स्याय च नमो नादेयाय च वयसन्ताय च नमः कूप्याय च और्याय च नमो वेद्याय च आत्व्याय च नमो मेघ्याय च विद्याय च नमो वार्क्याय च